भगवाने नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः। अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकं पाण्डवाश्चैव किमकुर्वत संजय। संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनः सदा आचार्यमुपसंगम्य राजा वचनमब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यमहतीं च भूयूढां द्रुपदपुत्रेण तव शिष्येण धीमता। अत्र शूरा महेश्वासः भीमार्जुन समायुधि युयुधानो विराटस्य द्रुपदस्य महारथः दुष्टकेतुश्चेकितानः काशीराजस्य वीर्यवान् कुरुजत्कोद्दिभोजस्य शैब्यस्य नरपुङ्गवः युधामन्युष्य विक्रान्तः उत्तमौजास्य वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः। अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तमा नायका मम सैन्यस्य सौम्यातं तां ब्रवीमि ते। भवान् भीष्मस्य कर्णस्य कृपस्य समितिञ्जयः अश्वत्थामा विकर्णस्य सोमदत्तिस्तदैव च अन्ये च बहवः शूराः मदते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः। अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदमेतेषां बलं भीमाभिरक्षितम्। अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु। Hold your legs, Pudvik. Confusion. Akunthundamakarya kotisui samaprabha vistata adedeva sarvakale sarvada वक्रतुंड महाकाय कोटिसूर्य समप्रभा निर्विघ्नं कुरवे देवा सर्वकालेषु सर्वदा। गुरु ब्रह्मा गुरु विष्णुः गुरुदेवो महेश्वरः गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिउद्यानगम्यं वन्दे विष्णुं भगवयहरं सर्वलोकैकनाथं।